स्कन्दमातादेवी अष्टोत्तरशतनामावळि ॐ स्कन्दमातायै नमः ॐ महामायाय नमः ॐ महादेवै नमः ॐ सर्वमङ्गलाय नमः ॐ शान्ताय नमः ॐ सर्वेश्वर्यय नमः ॐ दिव्यरूपाय नमः ॐ सुन्दरय नमः ॐ सर्वरक्षकराय नमः ॐ पार्वत नमः ॐ गौर नमः ॐ सर्वमङ्गलमङ्गलाय नमः ॐ भवान्याय नमः ॐ सर्वेश्वर नमः ॐ महाकालै नमः ॐ सर्वदेवतामयाय नमः ॐ चतुर्भुजाय नमः ॐ शोभाय नमः ॐ सर्वमङ्गलरूपिण्यै नमः ॐ सिद्धिदाय नमः ॐ सर्वर्थप्रदाय नमः ॐ स्कन्दजन्याय नमः ॐ कार्तिके मातरे नमः ॐ शक्तस्वरूपिण्यै नमः ॐ लोकमातरे नमः ॐ दिव्यमूर्तय नमः ॐ सर्वज्ञानप्रदाय नमः ॐ आनन्दरूपाय नमः ॐ सर्वशक्त्यय नमः ॐ महेश्वर्यै नमः ॐ सर्वरोगनिवारिण्यै नमः ॐ पापहरिण्यै नमः ॐ दुःखारिण्यै नमः ॐ सम्पद्वर्धिन्य नमः ॐ सर्वैश्वर्यप्रदाय नमः ॐ दुर्गाय नमः ॐ अमृताय नमः ॐ सर्वमङ्गलाय नमः ॐ सुप्रसन्नाय नमः ॐ सर्वदेवतार्चिताय नमः ॐ लोकपूजिताय नमः ॐ सर्वराध्याय नमः ॐ भक्तवत्सलाय नमः ॐ दयामयाय नमः ओम शक्ति स्वरूपिण्ये नमः ओम सर्वदैवत रूपिण्ये नमः ओम शांत स्वरूपाय नमः ओम भक्ति रूपाय नमः ओम भक्ति प्रदाय नमः ओम सर्व मोक्ष प्रदाय नमः ओम सर्व ताप नमः ओम ज्ञान प्रदाय नमः ओम जगन्मातरे नमः ओम परमेश्वरे नमः ಓಂ ಸರ್ವ ಸರ್ವಂಗಳಾಯ ನಮಃ ಓಂ ಸುಂದರ ನಮಃ ಓಂ ಸರ್ವಿದಾಯ ನಮಃ ಓಂ ಕಾಮದ ನಮಃ ಓಂ ಧರ್ಮದಾಯ ನಮಃ ಓಂ ಸರ್ವಂಗಳೂ ನಮಃ ಓಂ ಸರ್ವಸುಪ್ರಭಾ ನಮಃ ಓಂ ಸರ್ವ ಸರ್ವಸಂಪತ್ಕಾರ್ಯಯ ನಮಃ ಓಂ ಸರ್ವ ಸರ್ವೀಪ್ರದ ನಮಃ ಓಂ ಶಕ್ತಿಪೀಠನಿವಸಿ ನಮಃ ಓಂ ಸರ್ವತ್ಪೂಜಿ ನಮಃ ಓಂ ಶಾಂತಸ್ವರುಣ್ಯ ನಮಃ ಓಂ ಸುಮಂಾ ನಮ ಓಂ ಸರ್ವಪದ ನಮ ಓಂ ಸರ್ವಸಂಪದ ನಮಃ ಓಂ ದಿವ್ಯಮಂಗಳೂ ನಮಃ ಓಂ ಭವಣ್ಯಾ ನಮಃ ಓಂ ಸರ್ವೇಜಸ್ವಿ ನಮಃ ಓಂ ಅಮೃತಮೂರ್ತಾಯ ಓಂ ದಿವ್ಯಮತ ओम घ्न निवाण्य नम ओम आनंदमूर्ताय नम सर्वजगद्रक्षिण्य नम सर्वोक्ष नम ओं लोकेश्वर्य नम सर्वेय नम सर्वंगलमयाय नम ओं चतुर्भुजा नम ओं शंखपदराय नम ॐ सर्वलोकैकपूजिताय नमः ॐ भक्तनुग्रहकारिण्यै नमः ॐ सर्वदेवतारूपिण्यै नमः ॐ शक्तिस्वरूपिण्यै नमः ॐ भक्तमातरे नमः ॐ सर्वज्ञानमयै नमः ॐ चतुर्वेदरूपिण्यै नमः ॐ सर्वतीर्थनिवासिन्यै नमः ॐ पवित्राय नमः ओम परमेश्वर्याय नमः ओम लोकमंगलाय नमः ओम चिरंजीविन्यै नमः ओम सर्वसंपत् प्रदाय नमः ओम सर्वजगत्पालिन्यै नमः ओम सुप्रभाय नमः ओम भक्ति प्रदाय नमः ओम शांतय नमः ओम सुख प्रदाय नमः ओम सर्वराध्याय नमः होम सर्वताप निवारि नमः होम परम रूपाय नमः होम सर्वमंगलाय नमः होम आनंदमूर्तये नमः होम सुंदरमूर्तये नमः होम परमेश्वराय नमः होम स्कंदमातये नमः स्कंदमाता देवयष्टोत्तरशतनामवली संपूर्णम्